अस्मासि दिग्भागे इन्द्रो देवता इन्द्र प्रसादात् राज्याभिवर्धनमश्नुते तेन प्राचीन्ति सञ्जयति तं दक्षिणा परिवहन्ति श्री श्रीनिवासः परमं धनन्नः श्री श्रीनिवासः कुलदैवतन्नः सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणालम्बरे कीर्तिलक्ष्मीः सर्वारे सौम्यलक्ष्मीः मयुत विजयतामायुष्यमानम् धनम् वशम् बहुपुत्र लाभम् शत संवत्सरम् दीर्घमायुः कान्ताय कल्याण निधये निधये श्रीमान् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् शतमानम् भवति शतायु पुरुषस्येन्द्रियायुष्येवेन्द्रिये प्रतिदिशतिप्रसन्नवेङ्कटेश्वरप्रसादसिद्धिरस्तु सकलकल्याणसमृद्धिरस्तु।